श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं पञ्चनवतितमः सर्गः। आर्तानां राक्षसीनां तु लङ्कायां वैकुले कुले रावणः करुणं शब्दं शुश्राव परिदेवितं स तु दीर्घं विनिश्वस्य मुहूर्तं ध्यानमास्थितः बभूव परमक्रुद्धो रावणो भीमदर्शनः सन्दर्श्य दशनैरोष्ठं क्रोधसंरक्तलोचनः राक्षसैरपि दुर्दर्शः कालाग्निरिव मूर्तिमान् उवाच च समीपस्थान् राक्षसान् राक्षसेश्वरः क्रोधाव्यक्त कथस्तत्र निर्दहन्निव चक्षुषा महोदरं महापार्श्वं विरूपाक्षं च राक्षसं शीघ्रं वदत सैन्यानि निर्यातेति ममाज्ञया तस्य तद्वचनं श्रुत्वा राक्षसास्ते भयादिताः चोदयामासुरव्यग्रान् राक्षसांस्तान् नृपाज्ञया ते तु सर्वे ततेत्युक्ते राक्षसा भीमदर्शनाः कृतस्वस्त्ययनाः सर्वे तेरणाभिमुखाः ययुः प्रतिपूज्य यथा न्यायं रावणं ते महारथाः तस्तु प्राजल्य सर्वे भर्तुर्विजयकाङ्क्षिणः ततोवाच प्रहस्यैतान् रावणक्रोधमूर्छितः महोदर महापार्श्वौ विरूपाक्षं च राक्षसम् अद्य बाणैर्धनुर्मुक्तैर्युगान्तादित्यसन्निभैः राघवं लक्ष्मणं चैव नेष्यामि यमसाधनं खरस्य कुम्भकर्णस्य प्रहस्तेन्द्रजितोस्तथा करिष्यामि प्रतीकारम् अद्य शत्रुवधान वदादहम् नैवान्तरिक्षं न दिशो न च द्योर्नापि सागराः प्रकाशत्वं गमिष्यन्ति मद्भानजलदावृताः अद्य वानरमुख्यानां तानि यूतानि भागशः धनुषा राज शरजालेन वदिष्यामि पतत्रिणा अद्य वानरसैन्यानि रथेन पवनौजसा धनुस्समुद्रा उद्भूतैर् मतिष्यामि शरोर्मिभिः व्याकोश पद्मवक्त्राणि पद्मकेसरवच्चसाम् अद्य यूततटाकानि गजवत् प्रमताम्यहं सशरैरद्य वदनैः सङ्ख्ये वानरयूतपाः मण्डयिष्यामि वसुधां सनालैरिव पङ्कजैः अद्य यूतप्रचण्डानां हरीणां द्रुमयोधिनां मुक्तेनैकेषुणा युद्धे भेत्स्यामि च शतं शतम् अतो भ्राता च येषां वै येषां च तनयो हतः वदेनाद्य रिपोस्तेषां करोम्यश्रुम प्रमार्जनम् अद्य मद्बाणनिर्भिन्नैः प्रस्तीर्णैर्गत चेतनैः करोमि वानरैर्युद्धे यत्नवेक्ष्यतलां महीम् अद्य काकाश गृद्राश्च ये च मांसाशिनो अपरे सर्वांस्तान् तर्पयिष्यामि शत्रुमांसैशराहतैः कल्प्यतां मे रतः शीघ्रं क्षिप्रमानीयतां धनुः अनुप्रयान्तु मां युद्धे येत्र निशिष्टा निशाचराः तस्य तद्वचनं श्रुत्वा महापार्श्वोब अब्रवीत् वच बलाध्यक्षान् स्थितांस्तत्र बलं सन्त्वर्यतामिति बलाध्यक्षास्तु संयुक्ता राक्षसान्तान् गृहे चोदयन्त पर्ययुर्लङ्कां लघुपराक्रमाः ततो मुहूर्त
मुहूर्तान् निष्पेतु राक्षसा भीमदर्शनाः नदन्तो भीमवदना नानाप्रहरणैर्भुजैः असिभिः पट्टिशैशूलैर्गदाभिर्मुसलैर्हलैः शक्तिभिस्तीक्ष्णदाराभिर्महद्भिः कूटमुद्गरैः यष्टिभिर्विविधैश्चक्रैः निशितैश्च परश्वदैः बिन्दिपालैः शतघ्नीभिर् अन्यैश्चापि वरायुधैः अतानयन् बलाध्यक्षाश्च चत्वारो रावणाज्ञया रथानां नियुतं गात्रं नागानां नियुतत्रयम् अश्वानां षष्टिकोट्यस्तु खरोष्ट्राणां तथैव च पदातय यस्त्वसंख्याता जग्मुस्ते राजशासनान् बलात्यक्षाश्च संस्थाप्य राज्ञसेनां पुरस्थिताम् एतस्मिन्नन्तरे सूतः स्थापयामास तं वरं तं रथं दिव्यास्त्रवरसम्पन्नं नानालङ्कारभूषितं नानायुधसमाकीर्णं किङ्किणीजालसंयुतं नानारत्नपरिक्षिप्तं रत्न तम्भैरिवा विराजितं नदमयैश्चैव सहस्रकलशैर्वृतं तं दृष्ट्वा राक्षसा सर्वे विस्मयं परमं गताः तं दृष्ट्वा सहसोत्थाय रावणो राक्षसेश्वरः कोटिसूर्यप्रतीकाशं ज्वलन्तमिव पावकं द्रुतं सूतमसमयायुक्तं युक्ताष्टैस्तुरगं रथम् आरुरोह तदा भीमं दीप्यमानं स्वतेजसा ततः प्रयातः सहसा राक्षसै बहुभिर्वृतः रावण सत्त्वगाम्भीर्यात् वारयन्निव मेदिनीं ततश्च चासीन् महानादस्तूर्याणां तूर्याणां च ततस्ततः मृदङ्गैः पटगैः शङ्खैः कलहैः सह राक्षसाम् आगतो रक्षसां राजा छत्रचामरसंयुतः सीतापहारी दुर्वृत्तो भग्नग्नो ब्रह्मग्नो देवकण्टकः योद्धुं रघुवरेणेति शुश्रुवे कलहध्वनिः तेन नादेन महता पृथिवी समकम्पत तं शब्दं सहसा श्रुत्वा वानरा दुदुवुर्भयात् रावणस्तु महाबाहुः सचिवैः परिवारितः आजगाम महातेजा जयाय विजयं प्रति रावणेनाभ्यनुज्ञातौ महापार्श्वमहोदरौ विरूपाक्षश्च दुर्धर्षो रथानारुरुहुस्तथा ते तु हृष्टाभिनर्दन्ता नर्दन्तो बिन्दन्त इव मेदिनीं नादं घोरं विमुञ्चन्तो निर्ययुर्जयकाङ्क्षिणः ततो युद्धाय तेजस्वी रक्षो गणबलैर्वृतः निर्यया उद्यतधनुः कालान्तक यमोपमः तत प्रजाविताश्वेन रथेन समहारतः द्वारेण निर्ययौ तेन यत्र तौ रामलक्ष्मणौ ततो नष्टप्रभवः सूर्यो दिशश तिमिरावृताः द्विजाश नेतुर्गोराश संचचाल च मेदिनी ववश रुधिरं देवश चस्कलुश्च तुरङ्गमा ध्वजाग्रे न्यपतत् गृद्रो विनेदुश्च शिवाः नयनं चास्फुरद्वामं वामो बाहुरकम्पत विवर्णवदनश्चासीत् कञ्चिद्भ्रश्यत कणः कञ्चिद्भ्रश्यतस्वनः ततो निष्पततो युद्धे दशग्रीवस्य रक्षसः रणे निधनशंसीनि रूपण्येतानि जज्ञिरे अन्तरिक्षात्पपात्
तोल्का निर्गातस निस्वनाः विनेदुरशिवा गृद्र वायसैरभि मिश्रिताः एतान् चिन्तयन् घोरान् उत्पातान् समवस्थितान् निर्ययौ रावणो मोहात् पदार्थं कालचोदितः तेषां तु रथघोषेण राक्षसानां महात्मनां वानराणामपि चमूर् चमु चमूर् युद्धायैवाभ्यवर्तत तेषां तु तुमुलं युद्धं बभूव कपि रक्षसाम् अन्योन्यमाह्वयानानां क्रुद्धानां जयमिच्छतां ततः क्रुद्धो दशग्रीवः शरैकाञ्चनभूषणैः वानराणामनीकेषु चकारकदनं महत् निकृत्त शिरस केचिद् रावणेन वलीमुखाः केचिद् विच्छिन्न हृदयाः केचिद् श्रोत्र विवर्जिताः निरुच्छासाहता केचित् केचित् पार्श्वेषु धारिताः केचित् विभिन्न शिरसः केचित् चक्षुर्विनाकृताः दशानन क्रोध विवृत्त नेत्रो ययो यतो यतोभ्येति द्रतेन संख्ये ततस्ततस्तस्य शरप्रवेगं सोढुं न शे शोकुर्हर्यूतपानि सोढुं न शेकुर्हर्यूतपास्ते ततस्ततस्तस्य शरप्रवेगं सोढुं न शेकुर्हर्यूतपास्ते इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे पञ्चनवतितमः सर्गः।